स्टार्ट स्टार्ट हाँ करविजनम करविजनम विशेष करविजनम सुंदर करविजनम। हे व्यापारी तिष्ठतु एककरविजनस्य मूल्यं किम्? एक करविजनस्य मूल्यम् 1,000 रूप्यकाणि। करविजनस्य मूल्यम् अधिकम् अस्ति, किमर्थम्? एतत् सामान्य करविजनं नास्ति, विशेष करविजनम् अस्ति। मास्तु गच्छतु, अधिकमूल्यम् अस्ति। करविजनं करविजनं विशेष करविजनं सुंदर करविजनम्। विशेष करविजनं वा? हे सेवकः, करविजनस्य व्यापारीम् आनयतु। अस्तु महाराज। हे व्यापारी तिष्ठतु, महाराजः आह्वयति, आगच्छतु। अस्तु आगच्छामि। करविजनं करविजनं विशेष करविजनं सुंदर करविजनम्। हे व्यापारी, एककरविजनस्य मूल्यं किम्? एक करविजनस्य मूल्यम् 1,000 रूप्यकाणि, परन्तु 1 वर्षं जीवति। 1,000 रूप्यकाणि अधिकम् अस्ति। एतत् सामान्य करविजनं नास्ति, विशेष करविजनम् अस्ति, अतः मूल्यम् अधिकम् अस्ति। अस्तु, एकं करविजनं ददातु। धनं स्वीकरोतु, परन्तु एकं स्मरतु, करविजनं भग्नं भवति चेत् भवतः शिरच्छेदं करोमि। अस्तु महाराजः, धन्यवादः। सेवकः, करविजनस्य व्यापारीम् आनयतु। करविजनं भग्नम् अभवत्, तस्य शिरच्छेदं करोमि। अस्तु महाराजः। हे व्यापारी तिष्ठतु, महाराजः आह्वयति, आगच्छतु। नमस्ते महाराजा। करविजनं भग्नम् अभवत्, भवतः शिरच्छेद आद्य निश्चयेन भवति। दुष्टः असत्यम् उक्त्वा वञ्चनं करोति वा? न महाराज, असत्यं न वदामि। अहं चिन्तयामि करविजनस्य उपयोगं भवान् सम्यक् न कृतवान् इति, एतस्य उपयोगं शतं कृतवान्। पश्यन्तु, एवं कृतवान्। ओ अस्तु महाराज, करविजनस्य उपयोगम् एवं नास्ति। करविजनं मुखस्य पुरतः आनयतु, अनन्तरं मुखम् एवं करणीयं, तदा भग्नं न भवति। अतीव चतुरः अस्ति।